ओम श्री एकदन्तिस्तोत्रम् श्री गणेशाय नमः। नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहं मन्यसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः। पूजित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसो भावयुक्तो महामुनिः। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः। परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापाना ददन्ते भ्रान्तिजं महत् मरणं भिन्न भावाख्यं गणेशोऽहं कृतस्तव्या न भिन्नं परिपश्यामि तौ धृते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरु मां गणापत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि तव्याकृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये यो यो लीनो गजाननः सदा हृदि गणेशानं पश्यति सम्मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्यायः सोऽपि सद्गतिमाप्नुयात्। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहं मन्यसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः। पूजित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसो भावयुक्तो महामुनिः। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः। परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापाना
ददं ते भ्रान्तिजं महत् मरणं भिन्न भावाख्यं गणेशोऽहं कृतस्तव्या न भिन्नं परिपश्यामि तव धृते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरु मां गणापत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्र पूज्यस्त्वं सर्वमान्यो भविष्यसि तव्याकृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये यो यो लीनो गजाननः सदा हृदि गणेशानं पश्यति सम्मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्यायः सोऽपि सद्गतिमाप्नुयात्। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहं मन्यसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शन सुधापाना ददं ते भ्रान्तिजं महत् मरणं भिन्न भावाख्यं गणेशोऽहं कृतस्तव्या न भिन्नं परिपश्यामि तौ धृते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरु मां गणापत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्र पूज्यस्त्वं सर्वमान्यो भविष्यसि तव्याकृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये यो यो लीनो गजाननः सदा हृदि गणेशानं पश्यति सम्मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्यायः सोऽपि सद्गतिमाप्नुयात्। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहं मन्यसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः
पूजित्वा गणेशानं पुनस्तुष्टाव नारदः। रोमाञ्चित शरीरोऽसो भावयुक्तो महामुनिः। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः। परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापाना ददन्ते भ्रान्तिजं महत् मरणं भिन्न भावाख्यं गणेशोऽहं कृतस्तव्या न भिन्नं परिपश्यामि तौ धृते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरु मां गणापत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि तव्याकृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये यो यो लीनो गजाननः सदा हृदि गणेशानं पश्यति सम्मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्यायः सोऽपि सद्गतिमाप्नुयात्। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहं मन्यसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनस्तुष्टाव नारदः। रोमाञ्चित शरीरोऽसो भावयुक्तो महामुनिः। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः। परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापाना ददन्ते भ्रान्तिजं महत् मरणं भिन्न भावाख्यं गणेशोऽहं कृतस्तव्या न भिन्नं परिपश्यामि तौ धृते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरु मां गणापत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला।
एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि तव्याकृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये यो यो लीनो गजाननः सदा हृदि गणेशानं पश्यति सम्मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्यायः सोऽपि सद्गतिमाप्नुयात् नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहं मन्यसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः परेशाय परात्परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापाना ददन्ते भ्रान्तिजं महत् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्तव्या न भिन्नं परिपश्यामि तौ धृते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरु मां गणापत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि तव्याकृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये यो यो लीनो गजाननः सदा हृदि गणेशानं पश्यति सम्मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्यायः सोऽपि सद्गतिमाप्नुयात् नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परं तौ दर्शनेन हेरम्ब कृत्कृत्योऽहं मन्यसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वितः पूजित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसो भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे अमेयमाय चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार
नमस्ते चंद्रमौलये एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः परेशाय परात् परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हत्रे कत्रे सदा पात्रे नानाभेदमयाय च तौ दर्शनसुधापाना ददन्ते भ्रान्तिजं महत् मरणं भिन्न भावाख्यं गणेशोऽहं कृतस्तव्या न भिन्नं परिपश्यामि तौ धृते गणनायक शान्तिदं योगमासाद्य प्रसादात्तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरु मां गणापत्यं त्वं प्रेमयुक्तं च ते पदि इत्युक्त्वा वीररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि तव्याकृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्त्वा तस्य हृदये यो यो लीनो गजाननः सदा हृदि गणेशानं पश्यति सम्मुनिः स्वयम् इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्यायः सोऽपि सद्गतिमाप्नुयात् इति श्री एकदन्त